ಪ್ರತಿದಿನ ಹೇಳಲು ಎಲ್ಲರಿಗೂ ಗೊತ್ತಿರಲೇಬೇಕಾದ ಸಣ್ಣಪುಟ್ಟ ದೇವರ ಪ್ರಾರ್ಥನಾ ಸ್ತೋತ್ರಗಳು ಭಾಗ ಎರಡು ಗಣಪತಿ ಸ್ತೋತ್ರ ಶುಕ್ಲಾಂಭರದರಂ ವಿಷ್ಣುಂ ಶಶಿವರ್ಣಂ ಚತುರ್ಭುಜಂ ಪ್ರಸನ್ನ ವದನಂ ಸರ್ವ ವಿಘ್ನೋಪಶಾಂತಯೇ ಶ್ರೀ ವಿಷ್ಣು ಸ್ತೋತ್ರ ನಮಸ್ತೆ ಪುಂಡರೀಕಾಕ್ಷ ನಮಸ್ತೆ ಪುರುಷೋತ್ತಮ ನಮಸ್ತೆ ಸರ್ವಲೋಕಾತ್ಮನ್ ನಮಸ್ತೆ ತಿಗ್ಮಶತ್ರಿಣೇ श्रीतुलसीस्तोत्रा नमस्तुलसीकल्याणि नमो विष्णुप्रिये शुभे नमो मोक्षप्रदे देवी नमो सम्पत्प्रदायिनि श्रीनवग्रहस्तोत्र ॐ नमः सूर्याय चन्द्राय मङ्गलाय बुधाय च गुरुशुक्रशनिभिश्च राहुवे केतुवे नमः श्री श्रीअन्नपूर्णेश्वरिस्तोत्र नित्यानन्दकरि वराभयकरि सौंदर्य रत्नाकरी निर्दूता की लघोर पावनिकरी प्रत्यक्ष महेश्वरी प्रालेयाचला वंश पावन करी काशी पुराधीश्वरी भिक्षा देहि कृपावलंबन करी माता पूर्णेश्वरी श्री राम प्रार्थने रामाय राम भद्राय रामचंद्राय वेदसे रघुनाथाय नाथाय सीताय पतये नमः श्रीकृष्णप्रार्थने वसुदेवसुतं देवं कंसाचूर्णरामर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः श्रीगुरुराघवेन्द्रस्तोत्र पूज्याय राघवेन्द्राय सत्यमरताय चजता कलक्षा नमताधेन श्रीमहालक्ष्मीस्त्रोत्र नमस्ते स्तु महामा श्रीपीठे सुरपूजि शंकचक्र गदाहस्ते महालक्ष्मी नमोस्तु ते श्रीशारदास्त्र सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा नमस्ते शारदा देवी काश्मीरपुरवासिनी त्वामहं प्रार्थये नित्यं विद्यादानं च देहि मे श्री आञ्जनेयस्तोत्र मनोजवं मारुतातुल्यवेगं जितेन्द्रियं बुद्धिमातां वरिष्ठां ವಾತಾತ್ಮಜಂ ವಾನರ ಯೂಥ ಮುಖ್ಯಂ ಶ್ರೀರ ಶರಣಂ ಪ್ರಪದ್ಯೆ ಇವತ್ತಿನ ಮಾಹಿತಿ ಇಷ್ಟ ಆದರೆ ಲೈಕ್ ಮಾಡಿ ಮತ್ತಷ್ಟು ಮಾಹಿತಿಗಳಿಗೆ ಚಾನಲ್ನ ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಮತ್ತೊಂದು ಹೊಸ ಮಾಹಿತಿಯೊಂದಿಗೆ ಸಿಗೋಣ ವಿಡಿಯೋ ನೋಡಿದ್ದಕ್ಕಾಗಿ ಧನ್ಯವಾದಗಳು